दशमोऽध्यायः ध्यानम्। ओम उत्तप्त हेमरुचिरां रविचन्द्रवहनी नेत्रां धनुस्सरयुतां कुशपाशशूलम् रम्यैर्भुजैश्च ददतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्। ओम नमश्चंडिकायै। ओम ऋषिरुवाच निशुम्भं निहितं दृष्ट्वा भ्रातरं प्राणसंमितम् अन्यमानं बलं चैव शुम्भः क्रुद्धोद्ब्रवीद्वचः बलावले पादुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युद्धसे याति मानिनी। देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा अस्यैता दुष्टमय्येव विसन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुरेकैवासिस्तदाम्बिका। देव्युवाच अहं विभूत्या बहुवीर्य रूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषुवाच ततः प्रवृते युद्धं देव्या शुम्भश्चोभयोः पश्यतां सर्वदेवानाम् असुराणां च दारुणां सर्वर्षैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमद्भूय सर्वलोक भयंकराम् दिव्यान्यस्त्राणि सस्सो मुमुचे यान्यस्तथाम्बिका भभञ्जतानि तैत्रेन्दस्तत्प्रतिघातकर्तभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी भभञ्जलीलयैवोग्र हुङ्कारोच्चारणादिभिः ततः शर्षतैर्देवी माच्छादयति सोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेद चेखुभिः छिन्ने धनुषि दैत्रेन्द्रस्तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रं च भानुमान् अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वरः तस्यापतत एवासु खड्गं चिच्छेद चण्डिका धनुर्मुक्तैर्सितैर्बाणैश्चर्मचार्क करामलाम् हताश्वः तदा दैत्यश्छिन्न धन्वा विसारथिः जग्राहमुद्गरं घोरम् अम्बिका निधनोद्यतः चिच्छेदापतशस्तस्य मुद्गरं निस्तैसरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापिथा देवी तलेनोरस्य ताडयात् तलप्रहाराभियतो निपपात महीतले स दैत्यराजा सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युधे तेन चण्डिका नियुद्धं खेतदा दैत्यश्चण्डिका च परस्परां चक्रतुः प्रथमं सिद्ध मुनि विस्मयकारकाम् ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिच्छेप धरणीतले स चित्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया समायान्तं ततो देवी सर्वदैत्य जनेश्वरां जगत्यां पातयामास भित्त्वा शूलेन वक्षसि स गतासु पादोर्व्यां देवी शूलाग्रविच्छतः चालयन् सकलां पृथिवीं साध्यदीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थमतीवाप निर्बलं च बभुन्नभः उत्पाद मेघा शुल्काजे प्रागां संस्थे समं ययुः सरितो मार्गवाहिन्यस्तथा सन्त्रस्तपातिते ततो देवगणा सर्वे हर्ष निर्भरमानसाः बभूर्निहिते तस्मिन् गन्धर्वा ललितं जगुः अवादयंस्तथैवान्येन ऋतुश्चाप्सरोगणाः बभुः पुण्यस्तथा वाताः सुप्रभो भूद्दिवाकरः जज्ज्वलश्चाग्निः शान्ताः शान्तादिग्जन्तस्वनाः। ॐ श्री जगदम्बार्पणमस्तु।